चिदीशं चिदं स्वरूपा शरणैकनाथं श्रीनीलगोत्राधिपति वरेण्य सुरेन्द्रवन्यं प्रणतोऽस्मि नित्यं। शङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुवक्षणं सहारवक्षस्थलकौस्तुभस्त्रियं नमामि विष्णु शिरसाश्चतुर्भुजम्। ॐ हरेः ॐ नेमाधोमत्पिन्मानः मा जीवः वस्मै यजमानाय धेहि। ईड्यश्च सीवन्यश्च वाज। हरी बोला, हरी बोला, हरी बोला। प्रणवानस्य वेत दधातु एता ओमस्सुभगा विस्मरो पावि प्रक्षोभिस्रायो माना उदात्यैः ऋस्वा सती कवस्वा सम्भामान वारो देवी क्षत्रायो न भावम्।